स्नातस्या प्रतिमस्य मेरुशिखरे शच्या विभो शैशवे रूपालोकनविस्मया हृतरस भ्रान्त्या भ्रमच्चक्षुषा उन्मृष्टं नयनप्रभा धवलितं क्षीरोदका शङ्कया वक्त्रं यस्य पुनः पुनः सजयति श्रीवर्धमानो जिनः हंसां साहत पद्मरेणु कपिश क्षीरार्णवाम्भोभृतै कुम्भैरप्सरसां पयोद्धरभर प्रस्पर्धिभिः काञ्चनैः येषां मन्दररत्नशैलशिखरे जन्माभिषेकः कृतः सर्वैः सर्वसुरासुरेश्वरगणैः तेषां नतोऽहं क्रमान् अर्हद्वक्त्रप्रसूतं गणधररचितं द्वादशाङ्गं विशालं चित्रं बह्वर्थयुक्तं मुनिगणवृषभैर्धारितं बुद्धिमद्भिः मोक्षाग्रद्वारभूतं व्रतचरणफलं ज्ञेयभावप्रदीपं भक्त्या नित्यं प्रपद्ये श्रुतमहमखिलं सर्वलोकैकसारं निष्पङ्कव्योमनीलद्युतिमलसदृशं बालचन्द्राभदंष्ट्रं मत्तं घण्टारवेण प्रसृतमदजलं पूरयन्तं समन्तत् आरूढो दिव्यनागं विचरति गगने कामदः कामरूपी यक्ष सर्वानुभूतिर्दिशतु मम सदा सर्वकार्येषु सिद्धिम्।